त्रिपुरसुन्दरी अष्टकं कदम्बवनचारिणीं मुनिकदम्बकादम्बिनीं नितम्बजितभूधरां सुरनितम्बिनी सेवितां नवाम्बुरहलोचनाम् अभिनवाम्बुदश्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनवासिनीं कनकवल्लकीधारिणीं महार्षमणिहारिणीं मुखसमुल्लसद्वारुणीं दयाविभवकारिणीं विशदलोचनीं चारिणीं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनसालया कुचभरोल्लसन्मालया कुचोपमितशैलया गुरुकृपालसद्वेलया मदारुणकपोलया मधुरगीतवाचालया कयापि घनलीलया कवचिता वयं लीलया कदम्बवनमध्यगां कनकमण्डलोपस्थितां षडम्बुरहवासिनीं सततसिद्धसौदामिनीं विडम्बितजपारुचिं विकचचन्द्रचूडामणिं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कुचाञ्चितविपञ्चिकां कुटिलकुन्तलालङ्कृतां कुशेशया निवासिनीं कुटिलचित्तविद्वेषिणीं मदारुणविलोचनां मनसिजारिसम्मोहिनीं मतङ्गमुनिकन्यकां मधुरभाषिणीमाश्रये स्मरप्रथमपुष्पिणीं रुधिरबिन्दुनीलाम्बरां गृहीतमधुपात्रिकां मदविघूर्णनेत्राञ्चलां घनस्तनभरोन्नतां गलितचूलिकां श्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसिते क्षणां ससरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषोऽम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकां पुरन्दरपुरन्ध्रिकां चिकुरबन्धसैरन्ध्रिकां पितामहपतिव्रतां पटपटीरचर्चारतां मुकुन्दरमणिमणिलसदलङ्क्रियाकारिणीं भजामि भुवनाम्बिकां सुरवधूटिका चेटिकाम् इति श्रीमत्शङ्कराचार्यविरचितं त्रिपुरसुन्दरी अष्टकं सम्पूर्णम्।